श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्त इदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्गम् अकीर्तिकरमर्जुन। क्लैव्यमास्माकमः पार्थ नैतत्त्वयोपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठः परं तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इक्षुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपि हलोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगारुधिरप्रतिज्ञा न चैतद्विद्मकतरन्नो वर्यो यत्वा जयम यदि वा नो जयेयु यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतस्वभाव पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यां निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यान् यच्छोकमुच्छोषणमिन्द्रियाणा अवाप्य भूमावसपत्रमृद्यं राज्यं सुराना अपि चाधिपत्यम्। संजय उवाच एवमुक्ता ऋषिकेशं गुडाकेशः परं तप नो योऽस्यैति गोविन्दम् उक्त्वा तूष्णी बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्त इदं वचः। श्रीभगवानुवाच अशोचानन्वशोचस्त्वं प्रज्ञावादाश्च भाषसे गतासु न गतासूंच नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारौ यौवनैर्जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सौहृदत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्त्वस्त्वनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्यवस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्तैमे देहा नित्यशोक्ता शरीरिणः अनाशीनो प्रमेयस्य तस्माद्युध्यस्व भारत। एनं विद्यन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् नायं भुक्त्वा भविता वा न भूयम्। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं यो एनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावका न चैनं क्लेदयन्त्यापो नो शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुर् अचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं
तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवै जन्मामृतस्य च तस्मादपर्यार्थेन त्वं शोचितुमर्हसि अव्यक्तानि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन आश्चर्यवद्वदति तथैव चान्यम् आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वा पेनं वेद न चैव कश्चित् देहि नित्यमञ्जोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मापि चावेक्ष न विकम्पितुमर्हसि धर्म्याद्वियुद्धात् श्रेयोऽन्यच्छत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वार अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमिदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामण्यं करिष्यसि ततः स्वधर्मकीर्तिं च हित्वा पापमुवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्ति मरणादतिरिच्यते भयाद्रणातु परतं मत्स्यन्ते त्वां महारथाः येषाञ्च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादाञ्च बहून् वदिष्यन्ति तवाहिताः निन्नन्तस्तव सामर्थ्य ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्ग हित्वा वा भोक्ष्यसे महिम् तस्मद्दुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते पिहिता साङ्ख्ये बुद्धियोगे त्विमो शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्ध प्रहास्यसि नेहाभिक्रमणाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्तस्य धर्मस्य त्रायते महतो भयान् व्यवसायात्मिका बुद्धि एकेह कुरु नन्दन बहुशाखायन्यताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाच प्रवदन्त्य विपश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मान स्वर्गपरा जन्म कर्म फलप्रदां या विशेष बहुलां भोगैश्वरी गतिं प्रतिं भोगैश्वर्यप्रसक्तानां तया परुतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्यशया वेदा निःस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गो सत्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दुरेण यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणम् अविच्छ कृपणा फलहेतवः बुद्धियुक्तो जताहित उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगकर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तांसि निर्वेद स्तोत्रव्यस्य श्रुतस्य च श्रुतिवी प्रतिपन्ना ते यदा थास्यसि निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधिः किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्नेवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृहा वीतरागभयक्रोध स्थितिर्निरुच्यते य सर्वत्राणाभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मङ्गाणीव सर्वशा इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिना
रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो यपि कौन्तेय पुरुषस्य विपश्चितः इंद्रियाणि प्रमाथीनि हरन्ति प्रसवं मन तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्य इंद्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंस संगस्तेषुपजायते संगात् संजायते काम कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषयुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरसयुक्तस्य न चायुक्तस्य भावना न चाभावयतश्चान्तिरशान्तस्य कुतः सुखम् इंद्रियाणां हि उच्चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नां निमापसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशा इंद्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्या जागर्ति संयमी यस्या जागर्ति भूतानि सा निशा पश्यतो मुने आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरङ्कार स शान्ति अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः।